तत्रापि प्रतीयमानस्य तावत् द्वौ भेदौ द्वौ प्रकारौ इति वदति। प्रतीयमानस्य द्वौ प्रकारौ। इदानीं ध्वनेः द्वौ प्रकारौ वाच्यः प्रतीयमानः इति उक्तवान्। इदानीं वाच्यार्थः अत्र न विव्रियते इति तत् पार्श्वे स्थापितः। इतः परं वाच्यलक्षणध्वनिः अस्मिन् ग्रन्थे न स्पृश्यते। प्रतीयमानलक्षणो ध्वनिः इदानीं स्पृश्यते। प्रतीयमानलक्षणो ध्वनिः अपि द्विविधः। लौकिकः काव्यव्यापारैकगोचरः इति। प्रतीयमानः अर्थात् व्यञ्जनया गम्यमानः अर्थः अपि विविधः। सोऽपि लौकिकः काव्यव्यापारैकगोचरश्च। लौकिकः यः स्वशब्दवाच्यतां कदाचित् अधिशेते स च विधि निषेधाद्यनेकप्रकारो वस्तुशब्देन उच्यते। लौकिकः प्रतीयमानप्रकारः यः अस्ति सः कदाचित् स्वशब्दवाच्यताम् अधिशेते, अर्थात् कदाचित् स्वशब्देनापि प्रतिपादयितुं शक्यते। गतोस्तमर्का इत्युक्ते सति संध्यावन्दनं कुरु इति अर्थः प्रतीयते। तथा प्रतीयमानः अर्थः संध्यावन्दनं कुरु इति वाक्यविन्यासेन वाच्यस्तरेणापि प्रतिपादयितुं शक्यो भवति। कदाचित् सः स्वशब्दवाच्यताम् अधिशेते। संध्यावन्दनं कुरु इति साक्षात् उच्यते चेत् अस्मिन् वाक्ये व्यङ्ग्यरूपेण स्थितः, अस्मिन् वाक्ये वाच्यरूपेण स्थितो भवति। स च विधि निषेधादि अनेकप्रकारः वस्तुशब्देन उच्यते। विधि निषेधादि अनेकप्रकारतया अयम् अर्थः प्रतीयमानार्थः वस्तुशब्देन उच्यते। वस्तुध्वनिः इति वयं वदामः। वस्तुध्वनेः प्रपञ्चः बहु विस्तृतः अस्ति। यस्य कस्यचित् श्लोकस्य ग्रन्थस्य कथायाः वयं मेसेज् इति वदामः, वस्तुध्वनिः इति उच्यते। मेसेज् नीतिपाठः वस्तुध्वनिः वस्तुशब्देन उच्यते। सोऽपि द्विविधः। वस्तुरूपेण यः अस्ति सोऽपि द्विविधः। यः पूर्वं क्वापि वाक्यार्थे अलङ्कारभावम् उपमादिरूपतया अन्वभूत्, इदानीं तु अनलङ्काररूपः एव अन्यत्र गुणीभावाभावा सः पूर्वप्रत्यभिज्ञाबलाद् अलङ्कारध्वनिः इति व्यपदिश्यते ब्राह्मणश्रवणन्यायेन। वस्तुध्वनिः यः अस्ति, अयं वस्तुध्वनिः कदाचित् पूर्वम् अर्थात् वाच्यस्तरे यदा यदा प्रतिपादितः अस्ति तदा यत्किञ्चित् अलङ्काररूपं प्राप्तवान् आसीत्। तादृशार्थाः सन्ति। उदाहरणं मुखचन्द्रो विराजते इति वाक्ये मुखं चन्द्र इव शोभते इति यः व्यङ्ग्यार्थः प्रतीयते सः व्यङ्ग्यार्थः वाच्यस्तरे यदि स्यात् तस्य साक्षात् तथा उक्तवान्। मुखं चन्द्र इव शोभते इति वाक्यम् उक्तवान्। तद् वाक्यं किमुच्यते अस्माभिः? कः अलङ्कारः तत्र अस्ति? उपमालङ्कारः अस्ति। तर्हि मुखचन्द्रो विराजते इत्यत्र यः अर्थः ध्वन्यते
मुखचंद्रो विराजते इत्यत्र ध्वन्यमानः अर्थः पूर्वं केषुचित् वाक्येषु वाच्यस्तरेणापि दृश्यमानः कश्चित् अलङ्कारः इति अस्माभिः स्वीकृतः। वाक्यान्तरे तु व्यङ्ग्यत्वं प्राप्तः। एवं वाक्यान्तरे व्यङ्ग्यत्वं प्राप्तवान्, अन्यस्मिन् वाक्ये सः वाच्यस्तरेण तिष्ठति, तस्य इदानीं मर्मार्थं दर्शयति। यः पूर्वं क्वापि कुत्रचित् वाक्ये वाक्यार्थे क्वापि वाक्यार्थे अलङ्कारभावम् उपमादि रूपतया अन्वभूत् मुखं चंद्र इव शोभते इति वाक्ये सः अर्थः यत्किंचित् अलङ्काररूपताम् अनुभूतवान्। उपमालङ्कारः इति उच्यते अस्माभिः। तदलङ्काररूपं सः प्राप्तवान्। इदानीं तु अनलङ्काररूपः एव। इदानीं तु नाम यदा सः व्यज्यमानावस्थायां तिष्ठति तदा सः अलङ्काररूपः न भवति। अलङ्कारः इति तु अन्यः कश्चित् अलङ्कार्यः अस्ति चेत् सिद्ध्यति। तथैव खलु अलङ्कार्यः अर्थः अस्ति चेत् अयम् अलङ्कारो भवति। अलं करोति इति अलङ्कारः। कमलङ्करोति इति प्रश्ने सति स्वभिन्नं कञ्चन अर्थम् अलङ्करोति। अर्थात् अलङ्काररूपी यः अर्थः अस्ति ततः उपरि अपि कश्चित् अर्थः अस्ति, तमर्थं सः अलङ्करोति। यथा वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये इत्यादि श्लोके भगवद्विषया रतिः, शृङ्गारः, भावः, रसः इति उच्यते। रस्यते आस्वाद्यते इति व्युत्पत्त्या भावोऽपि रसः इत्यस्ति खलु। इदानीमत्र वागर्थौ इव सम्पृक्तौ वागर्थौ इव इत्युपमायाः योजनं यत् कृतं कविना सः अलङ्कारः इत्युच्यते। सः किं करोति? वाच्यार्थं भूषयन् पर्यन्ते यः भावः उच्यमानः अस्ति तस्य शोभां वर्धयति। तर्हि अलङ्कार्यः पर्यन्ते रसः अलङ्कार्यः अस्ति इति कारणात् अयम् अलङ्कारः इति वक्तुं शक्यः। अलङ्कार अलङ्कार्यभावौ परस्परं सापेक्षौ। अलङ्कार इति वक्तव्ये कारणं तदेव, सः कञ्चन अन्यमर्थं शोभयति। यथा अस्माभिः अत्र मुख्यद्वारादिषु विद्युद्दीपमालिका, पुष्पमालिका इत्यादिकं स्थाप्यते शोभार्थं। तथा एव अत्र सुन्दरं सादृश्यं कालिदासः वाक्ये निक्षिप्तवान्। सुन्दरं सादृश्यं समग्रं वाक्यार्थं सुन्दरीकरोति, तद्वारा तत्र प्रतिपाद्यमानं रसञ्च सुन्दरीकरोति। अत एव तैः प्रागेव दृष्टान्तः कोऽपि उक्तः अस्ति। कटककुण्डलादि अलङ्काराः देहे शोभां वर्धयन्तः पर्यन्ते आत्मनः शोभां वर्धयन्ति। अत्र किं जातमस्ति? वस्तुध्वनिः अलङ्कारध्वनिः इति अस्माभिः उच्यते। तत्र वस्तुध्वनिः अलङ्कारध्वनिः इत्यनयोर्मध्ये वस्तुतः महत् पार्थक्यं नास्ति। वस्तुध्वनिः केवलं मैटर् भवति, विषयः तत्र तिष्ठति। विषयः यदि यत्किञ्चित् अलङ्कारलक्षणोपेतो भवति तर्हि अलङ्कारध्वनिः इति वस्तुध्वनेः एव किञ्चित् रूपान्तरं भवति। यत्किञ्चित् अलङ्कारलक्षणं सङ्गच्छते तत्र।
गतोष्टमर्गः संध्यावन्दनं कुरु यत्किञ्चित् अलङ्कारलक्षणं न सङ्गच्छते तत्र वाक्ये, तस्मात् तत् नार्मल् अस्ति। मुखचन्द्रो विराजते इति उच्यते चेत् मुखं चन्द्रैव शोभते इत्याकारकव्यङ्ग्यार्थः अस्ति। तत्र उपमालङ्कारस्य लक्षणं सङ्गच्छते अलङ्कारध्वनिः। वस्तुध्वनेः एव इतोपि किञ्चित् सुन्दरं रूपम् अलङ्कारध्वनिः। तस्मात् एषः किं कथयति, यः पूर्वं क्वापि वाक्यार्थे अलङ्कारभावम् उपमादिरूपतया अनुभूत्, इदानीं तु अर्थात् प्रतीयमानावस्थायां तु अनलङ्काररूपः, अथवा स एव प्रधानतया न कञ्चन अर्थं न भूषयति, न अलङ्करोति। अनलङ्काररूप एव। किमर्थम्? अन्यत्र गुणीभावाभावात्, अन्यस्मिन् अर्थे अयं गुणीभूतः न भवति। मुखचन्द्रो विराजते इत्यत्र सादृश्यं यत् व्यज्यमानमस्ति, व्यज्यमानं सादृश्यम् अपरत्र गुणीभावं न प्राप्नोति। गुणीभूतः अयमर्थः नास्ति। अलङ्कारध्वनिः इत्युच्यते अस्माभिः। अनलङ्काररूपः एव अन्यत्र गुणीभावस्य अभावात्। अन्यत्र अप्रधानः भवति चेत् अलङ्करोति। यथा द्वारे पुष्पमालिका, पुष्पमालिका द्वारे अप्रधाना, अस्माकं द्वारमेव प्रधानम्। यदि पुष्पमालिका प्रधाना तर्हि द्वारमेव अलङ्कारः स्यात्, पुष्पमालिका अलङ्कार्या स्यात्। तथा तु लोके नास्ति। प्रधानः अलङ्कार्यः इत्युच्यते। अलङ्कारध्वनिस्तरे किं जातं, यः प्रतीयमानः अर्थः अस्ति सः यत्किञ्चित् अलङ्कारलक्षणोपेतः, किन्तु सः कञ्चन अन्यमर्थं न अलङ्करोति। तर्हि अलङ्कारध्वनिः इति किमर्थमुच्यते? ब्राह्मणश्रवणन्यायेन इति उच्यते। ब्राह्मणश्रवणन्यायः इति साहित्यदर्पणग्रन्थे प्रायः आसीत्। दर्पणकारः अपि अस्मादेव स्वीकृत्य कथयति। ब्राह्मणश्रवणन्यायेन इति लोचनकारेण प्रथमतया उक्तमस्ति। पूर्वं कश्चित् ब्राह्मणः बौद्धानां प्रभावात् श्रमणकः संवृत्तः। कदाचित् मार्गेण गच्छन् आसीत्, तदा कैश्चिदुक्तं श्रवणः गच्छन्नस्ति, सर्वैः न ज्ञातम्। अतोपि अस्मद्ग्रामीयः एव अयं पूर्वतनः सम्प्रति श्रवणसंवृत्तः इति ज्ञापयितुं ब्राह्मणश्रवणः अयम् इत्युक्तम्। नायं ब्राह्मणः सम्प्रति, अथापि प्राक्तनस्मृतिबलात् अयं ब्राह्मणः इत्युच्यते। अलङ्कारध्वनिः नाम तथा एव। पूर्वं तादृशः अर्थः अस्माभिरलङ्कारः इति व्यवहृतः आसीत्, सम्प्रति तु अयं न अलङ्कारः, अलङ्कार्यः, अथापि प्राक्तनस्मृतिबलात् अलङ्कारध्वनिः इति व्यवहारः। राजाः अत्र सन्ति, तेषां ब्रह्मचारिनाम वा सन्यासिनाम वा भिन्नं वर्तते। अथापि विनोदमहाराजः, सोमशेखरमहाराजः इति पूर्वस्मृतिबलात् अप्रधानप्रयोगः। एवमेव खलु तत्र तद्रूपताभावेन सः पूर्वप्रत्यभिज्ञाबलात् अलङ्कारध्वनि इति व्यपदिश्यते। पूर्वप्रत्यभिज्ञाबलात् ब्राह्मणश्रवणं न्याये तद्रूपताभावेन तु उपलक्षितं वस्तुमात्रम् उच्यते। यद्यलङ्काररूपत्वं नास्ति तर्हि वस्तु तत् केवलं वस्तुध्वनिः इति व्यवहारः। मात्रग्रहणेन हि रूपान्तरं निराकृतम्। यदि मात्रम् इति उक्तं वस्तुमात्रं
सत्यं वस्तुमात्रम् इति कारिकाया वृत्तिभागे अस्ति। सत्यं वस्तुमात्रं तर्हि तद् भिन्नः अर्थः भिन्नरूपेण न सम्भवति इत्यर्थः। यस्तु स्वप्ने अपि न स्वशब्दवाच्यः न लौकिकौ व्यवहारापतितः किन्तु तत्परम् ईदृशमेव अस्माकं किञ्चित् दुष्टं किमपि नास्ति, दीर्घसम्बन्धकल्पनं करोति। शब्दसमर्प्यमाण हृदयसंवादसुन्दर विभावानुभाव समुचित प्राग्विनिविष्टरत्यादिवासनानुराग सुकुमार स्वसंविदानंद चर्वणा व्यापार रसनीय रूपो रसः। रससिद्धान्तस्य समग्रं रूपम् अत्रैव अस्ति। यस्तु स्वप्नेपि स्वशब्दवाच्यतां न लौकिक व्यवहारापतितः न यस्तु स्वप्नेपि न स्वशब्दवाच्यः किन्तु यः स्वप्नेपि स्वशब्दवाच्यः न भवति अपि च लौकिक व्यवहार आपतितः अपि न भवति। अर्थात् लौकिकवाक्येन कदाचिदपि प्रतिपादयितुम् अशक्यः इत्यर्थः। वस्तुध्वनिः अलङ्कारध्वनिर्वा लौकिकवाक्येनापि प्रतिपादयितुं शक्यः तथा सम्भवति लोके। किन्तु कीदृशः अयं शब्दसमर्प्यमाण समर्प्यमाणाः के विभावादयः तत्र अन्वयः कल्पनीयः। शब्दसमर्प्यमाण हृदयसंवादसुन्दर विभाव अनुभावाद्या हृदयसंवादसुन्दराः हृदयस्य संवादः नाम हृदयस्य सूटेबलिटी हृदयसंवादसुन्दर विभावादयः अर्थाः ये सन्ति तत् समुचिता तद् उचिता अर्थात् या पुरस्ताद् वर्ण्यमान पदार्थ यादृश अस्ति तद् वर्णित अर्थ अनुगुण वासना अस्माकं मनसि उत्तिष्ठति खलु। समुचित प्राग्विनिष्ट रत्यादि वासना प्राग्जन्मनि संस्काररूपेण विनिविष्टाः रत्यादि वासना अर्थात् स्थायी भावरूपेण विद्यन्ते। तद् वासना अनुरागः नाम वासनाया वस्तुतः प्रत्यभिज्ञाप्रभावात् वदति। योगशास्त्रेऽपि तथा अस्ति। अनुरागः नाम तन्मयता इत्यर्थः। मम चित्तं विषयेण यदा उपहितं भवति तदा विषयोपरक्तं मनः इति भवति। अनुरक्तम् उपरक्तं तथा जपापुष्पं स्फटिकमणिना उपहितं भवति तदा स्फटिकमणिः रक्तः भवति। एवं वासना जागरिता यदा भवति तदा अस्माकम् अन्तःकरणं तद्वासनया अनुरक्तं भवति, उपहितं भवति। अर्थात् तद्वासना उपाधियुक्तं भवति। तादृशवासना अनुरागेण सुकुमार स्वसंविदानंद चर्वणा व्यापार रसनीय रूपो रसः। तादृश स्थायी भाव उद्रेकात् अंतःकरणे तदनुरागः यदा व्याप्नोति तदा स्वसंविदानंद चर्वणा रसनीय रूपो रसः। स्वसंविदानंद स्वसंवित् स्वसंवेदनं स्वसंवित् आत्मा एव
स्वसंविद आनन्दः यः अस्ति तस्य चर्वणारूपौ व्यापारेण रसनीयः, चर्वणारूपौ व्यापारेण आस्वादनीयः। चर्वणा नाम आस्वादनम् इत्येव अर्थः। रसानुभवे किं भवति? आत्मा आत्मनि स्थितम् आनन्दम् एव अनुभवति। आत्मा आत्मनि स्थितम् आनन्दम् अनुभवति। तत्र आनन्दस्य प्रकारः अर्थात् भेदः वासनानुरागेण सिद्ध्यति। अत एव अस्माभिः शृङ्गाररसः, करुणरसः, हास्यरसः इति पृथक् उच्यते। वासना किं करोति? आत्मनः आनन्दस्य अनुभवे पार्थक्यं जनयति। अनुभवः कस्य? आत्मनः। कुत्र? आत्मनि। कः अनुभवः? आत्मनः एव अनुभवः। तदेव सः कथयति, स्वसंवित् आनन्दचर्वणा व्यापार रसनीयः। स्वसंवित् रूप आनन्दः, आत्मानन्दः यः अस्ति, संवित् नाम आत्मनः अनुभवः। आनन्दचर्वणा व्यापार रसनीय रूपो रसः। तादृश आत्मचर्वणा व्यापारेण एव रसनीयः, आस्वादनीयः। मधुरम् आवश्यकं चेत् गुडस्य चर्वणेन प्राप्तुं शक्यमस्ति। शर्करा आस्वादनीया चेत् तत् शर्करास्वादनेन शक्यते, किन्तु रसः आस्वादनीयः चेत् आत्मा एव चर्वणीयो भवति इत्यर्थः। लोचनकारः बहु गाम्भीर्येण कथयति। अत एव अयं कदाचिदपि लौकिकः न भवति, स्वशब्दवाच्यतां न अधिशेते। तो हि शब्दादिभिः न गम्यते आत्मा। इदानीम् आत्मनः आनन्दः आच्छन्नप्रायः। आनन्दः आच्छन्नप्रायः किमर्थम्? आत्मनः ज्ञानं नास्ति। आत्मनः अज्ञानकारणात् स्वरूपम् आच्छादितं। स्वरूपे आच्छादिते सति किं जातं? बुद्ध्या अंतःकरणेन यद्यत् प्रदर्शितं तदेव पश्यति आत्मा, स्वं न पश्यति। अस्माकं स्थितिः अपि इत्थमेव अनुभूयते। वयं कदाचित् यद्यपि वयम् आत्मावलोकनं न कुर्मः, विषयावलोकनं कुर्मः। बुद्धिः यं यं पदार्थं गृह्णाति तं पदार्थं पश्यति आत्मा। किमर्थं? स्वस्वरूप अननुभवः। नैष्कर्म्यसिद्धिं भवन्तः पठितवन्तः। अत्र कथयति, सर्वानर्थहेतुः आत्मानवबोध एव इति वाक्यमस्ति। आत्म अनवबोधः एव सर्व दुःखहेतुः। आत्मबोधः भवति चेत् न भवति। इदानीम् आत्मबोधः इति बुद्ध्या कश्चित् बोधः अस्माभिः स्वीक्रियते। अयं कीदृशः अस्ति? अहं मानवः इत्यादि लक्षणः बोधः। अयं न आत्मबोधः। तर्हि किं जातं? सत् चित् आनन्दः इति विभिन्नलक्षणत्रयं यदुच्यते अस्माभिः, तत् किं जातं? देशकालादिद्वारा विवर्तितं जातम्। आत्मनः सत्ता यत्किंचित् देशमवलम्ब्य एव अनुभूयते। देशः आगतश्चेत् किं जातं? लिमिटेशन् आगतम्। अखण्डतायामेव आनन्दः। तर्हि चित् ज्ञानं विषयैः आक्रान्तं, विषयतन्मयं ज्ञानं। विषयः कीदृशः? विषयः परिच्छिन्नः।
द्वैतमयः। तस्मात् विषयाः भिन्नाः भिन्नाः एव अस्माभिः गृह्यन्ते। यथा उत्पीठिका, ग्रन्थः, लेखनी, ध्वनिवर्धकं, जनाः, भित्तिका, व्यजनं, प्रकाशः। प्रकाशः इत्याकारकं ज्ञानं केवलं प्रकाशपदार्थमवलम्ब्य एव तिष्ठति, अन्यत्र तु न व्याप्नोति। परिच्छिन्नः विषयः यावान् परिच्छिन्नः तत्सम्बन्धि ज्ञानं तावदेव परिच्छिन्नं भवति। एवम् आत्मनः अनन्तं यत् ज्ञानं तत् बहुषु वस्तुषु पृथक् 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 इव अनुभूयते। एवं द्वैतापत्तिः जाता अस्ति। इदानीं ज्ञानं स्वस्वरूपात् च्युतम् इव अस्ति इति कारणादेव तत्र आनन्दः न अनुभूयते। तो हि आनन्दस्य साधकं ज्ञानं। संवेदनं विना ज्ञानं न भवति, सुखं न भवति। ग्रामप्रदेशे कश्चित् पदार्थः लभ्यते, तत्र अस्ति वा न ज्ञायते। तत् मुखे स्थाप्यते चेत् प्रायः अर्धघण्टापर्यन्तं यत्किञ्चित् फीलिङ्ग् एव न भवति। जिह्वायां स्थाप्यते चेत् गुडं खादतु, मरीचिकां खादतु, किमपि खादतु, फीलिङ्ग् न भवति। अस्माकं प्रदेशे तथा अस्ति, फीलिङ्ग् एव न भवति। फलं नास्ति, तत् सस्यं, सस्यस्य पत्रं खाद्यते चेत् तथा भवति। मिष्टान्नं खाद्यते चेत् मिष्टानुभवः न भवति। ज्वरः भवति चेदपि भवति। अपि च डयाबिटिस् कृते एकम् औषधम् अस्माकं प्रदेशे लभ्यते। तस्य वृक्षस्य नाम अस्ति मधुनाशिनी। मधुनाशिनी इति इंटरनेट मध्ये प्रायः स्यात्। मधुनाशिनी इति भवति। तस्याः पत्रं मुखे स्थाप्यते चेत् अर्धघण्टापर्यन्तं स्वीट् अनुभवः न भवति जिह्वायां। यत्किञ्चित् स्वीट् स्थापयतु मृत्तिकाखण्डः एव। तर्हि माधुर्यस्य अनुभवे तत्साधकं संवेदनम् आवश्यकम्। अस्माकं चिद्रूपं विषयैः आक्रान्तमस्ति इति कारणात् तत् स्वस्वरूपतः न अनुभूयते। तस्मात् स्वरूपानन्दः अपि न अनुभूयते। किन्तु एवं सच्चित् आनन्दरूपं यदस्ति एतस्य क्षणं स्वस्वरूपानुभवं कारयति काव्यव्यापारः। तस्मात् सः काव्यव्यापारैकगोचरः इति वदति लोचनकारः। सः रसः इति अस्माभिः उच्यते। तो हि आनन्दः इति यत् वस्तु आत्मभिन्ने वस्तुनि नास्ति। गन्धः इति बहुषु वस्तुषु लब्धुं शक्यः। शैत्यं बहुषु वस्तुषु प्राप्तुं शक्यः। माधुर्यं बहुषु वस्तुषु प्राप्तुं शक्यः अस्ति। किन्तु आनन्दः अयं बाह्यपदार्थात् प्राप्तुं न शक्यः। बाह्यपदार्थैः यः आनन्दः अस्माभिरनुभूयते तत्पदार्थानुभवे एकवारं बाह्यधर्मविस्मरणम् अपेक्षितं। तत्क्षणे आनन्दानुभवः भवति। यत्किञ्चित् गानश्रवणेन आनन्दः जातश्चेत् अस्माभिः अज्ञाततया एव एकवारम् अध्यारोपितानां धर्माणाम् एकवारं विस्मरणं, विगलनं, शैथिल्यं भवति एव। तदा एव आनन्दानुभवः भवति। तस्मात् सर्वे अपि एकवारं
स्वस्मिन् स्थिताः भवन्ति आनन्दानुभवे। यत्किञ्चित् आनन्दानुभवः अस्तु, वृक्षं दृष्ट्वा आनन्दानुभवः अस्तु, अथवा यत्किञ्चित् खाद्यं मुखे स्थापयित्वा अहो अहो इति कथयतु, तन्मयता क्षणं सम्पद्यते एव। किन्तु तन्मयता विषयम् अवलम्ब्य, विषयं विहाय न। तस्मात् ईदृशसुखानां त्यागः कर्तव्यः इति उक्तम्। स्पर्शान् कृत्वा बहिर्बाह्यान्, बाह्यस्पर्शेषु असक्तात्मा, बाह्यस्पर्श नरमन्ते इत्यस्ति खलु, विजितात्मा। बाह्यस्पर्शं न इच्छन्ति तत्र अस्ति, श्लोकं न स्मरामि। अर्थात् अस्माकं अंतःकरणे विषयानुभवः यः यः सम्भवति तेन साकम् आत्मा तन्मयतां प्राप्नोति। आत्मानात्मनोः अन्योन्याध्यासः इति उक्तिरपि अत्र सङ्गच्छति। तन्मयतां प्राप्नोति। किन्तु तादृशतन्मयतां विना यदा स्वस्मिन्नेव स्थितो भवति तदा पूर्णानन्दानुभवं प्राप्नोति। रसानुभवकाले किं भवति, तस्य नाना तन्मयतानाम् अपगमनेन केवलम् एकतन्मयता तिष्ठति, स्थायीभावात्मकतन्मयता तिष्ठति। तस्मात् किं जातं, डिस्टर्बेन्स् तत्र बहूनि प्रनष्टानि सन्ति। पुनः सः स्थायीभावः यत्र आत्मा तन्मयः जातः अस्ति, सः स्थायीभावः साधारणीकृतः। साधारणीकृतः इत्यस्य अर्थः विशेषधर्मशून्यो जातः, निर्विशेषो जातः। निर्विशेषो जातः इति कारणादेव सर्वैः आस्वाद्यः। विशेषः जातश्चेत् सर्वैः आस्वाद्यो न भवति। पूर्वं वर्गेषु मया बहुभिः दृष्टान्तैः तदुक्तम्। एतत् ध्वनिमुद्रकमस्ति, एतत् साधारणीकृतं नास्ति एतत्, अतः मया एतत् स्वीकर्तुं न शक्यम्। ध्वनिवर्धकम् एतत् साधारणीकृतं नास्ति, अत एव मया मद्गृहे स्थापयितुं न शक्यम् एतत्। एवं भवति सर्वं जगत् सविशेषं सत्येव प्रवर्तते। विशेषः अस्ति अत्र, अत एव रिस्ट्रिक्षन्स् आगतानि सन्ति। अत एव अस्माकं धर्मशास्त्रानुसारेण जीवनम् आवश्यकम् इति जातम्। यतोहि कश्चित् गच्छन् परस्त्रीं पश्यति चेत् पापम्। जनरलैज्ड नास्ति सा। पश्यामि अहं, मा पश्यतु। जनरलैज्ड नास्ति। तो अस्माकं रसः न तथा साधारणीकृतः। अतः यः कश्चित् तत्र एंटर् कर्तुमर्हति। अतएव श्रीकृष्णः राधिकां चुम्बन् तिष्ठति, तादृशं दृश्यं सर्वे पश्यन्ति। भवान् कुत्रचित् बेड्रूम् गत्वा बाह्यलोके विण्डोतः पश्यति चेत् श्रीकृष्णस्य जन्मस्थाने तिष्ठति। तर्हि किं जातं, तत् वैयक्तिकं, तत्र अस्माकं प्रवेशः न युक्तः। साधारणीकृतत्वादेव रसः सर्वैः आस्वाद्यः।
किन्तु अस्माभिः लौकिकस्तरे अनुभूयमाना स्थायिभावा एव, किन्तु ते सविशेषाः अनुभूयन्ते, निर्विशेषाः न अनुभूयन्ते। तत्र ममेति न ममेति च इति दर्पणकारस्य कारिका अस्ति खलु। वेदो न विद्यते परस्य न परस्येति ममेति न ममेति च, एवं भेदः न भवति। वेदान्ते इत्थमेव विशेषाः सम्प्रति अध्यारोपिताः सन्ति अस्मासु। तथैव खलु भेदबुद्धिः अध्यारोपिता अस्ति। देहे अस्मि अहं, शरीरी, मनुष्यः, प्राणी, स्थूलः, कृशः, गच्छामि, पश्यामि, लङ्घयामि इत्यादि रीत्या विशेषाः अध्यारोपिताः सन्ति। ते यदा विद्यया निवार्यन्ते तदा विशेषम् आत्मरूपं तिष्ठति। वेदान्तसाहित्यशास्त्रयोः अत्यन्तमैत्री अस्ति। एवं मैत्री कयोश्चिदपि शास्त्रयोः नास्ति। अन्यानि शास्त्राणि वेदान्तशास्त्रस्य दासाः भवन्ति। साहित्यशास्त्रं तु मित्रं, सुहृत्। यतोहि समानसख्य व्यसने सति मैत्री इत्युच्यते। साहित्यशास्त्रस्य वेदान्तशास्त्रस्य च समानयोगक्षेमः। तस्मात् मैत्री। व्याकरणादीनां तादृशी स्थितिः नास्ति। व्याकरणादिशास्त्रलोकाः किं कुर्वन्ति? बहिः पैंट सूट बूट बहु भवति। वेदान्तशास्त्रं यदा पुरस्तात् आगच्छति इति कम्पते। वेदान्तशास्त्रस्य पुरतः किमपि न चलति। कदाचित् स्वीयं कदाचित् मोक्षं प्रतिपादयन् अस्ति चेत् व्याकरणशास्त्रलोकः वेदान्तशास्त्रेण उच्यते स्वप्नात् उत्तिष्ठतु, स्वप्नात् उत्तिष्ठतु। अवलोकयन्तु भवन्तः कथं कथयन्ति। तस्मात् अलङ्कारशास्त्रस्य अत्यन्तं मूर्धन्यं स्थानं विद्यते। अत एव उक्तपादाद्याः अत्र प्रवृत्ताः सन्ति। तर्हि प्रतीयमानः इति यः ध्वनिः सः त्रिविधः: वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिः इति पर्यन्ते उक्तः। पर्यन्ते उक्तः रसध्वनिः यः अस्ति, अयं रसध्वनिः कदाचिदपि वाच्यतां न प्राप्नोति। अयं वाच्यार्थरूपेण वक्तुं न शक्यः। तादृश विभावादिवर्णनं क्रियते चेत् तादृशवर्णनेन तन्मयतां प्राप्य तन्मयतायामपि पुनः साधारणीकरणद्वारा तेन आत्मना आत्मा एव चर्व्यते, आत्मना आत्मा एव आस्वाद्यते। इदानीम् आत्मना आत्मा आस्वादयितुं न शक्यः। किमर्थं? सविशेषाः स्मः वयं। निर्विशेषत्वम् आपाद्य आत्मा आत्मना चर्वणीयः अस्ति। विशेषत्वस्य आपादने कर्तव्ये काव्यमावश्यकम्। बहु सिंपल अस्ति। अद्वैते यथा उच्यते आत्मनः विशेषत्वं सम्पादयितुं
भक्ति, योगः, ध्यानम् इत्यादिकं कर्तव्यम्। तेन अध्यारोपितानाम् अंशानाम् अपगमनं भवति। नेति नेति इत्युक्तं खलु श्रुतौ। एवं तु न, एवं तु न, एवं तु न इति यदुत प्राप्तनिर्देशप्रतिषेधद्वारेण नेति नेति इति उच्यते इति भाष्यकारेण उक्तम्। इदानीं लोकप्रमाणतः ये ये धर्माः अध्यारोपिताः सन्ति अस्मासु, तेषां निवारणं करणीयमस्ति। निवारणार्थं शास्त्रे मार्गोपायाः उक्ताः सन्ति। एवं लौकिकस्तरे आत्मनः निर्विशेषत्वसम्पादनार्थं काव्यमार्गः आश्रयणीयो भवति। व्यवहारमार्गेण अस्तु न भवति, सविशेषमेव व्यवहारे कार्यं भवति। विशेषत्वं विना सुखं न अनुभूयते। सुखं नाम शुद्धं सुखं न अनुभूयते। विशेषत्वस्य लौकिकस्तरः रसानुभवः, पारमार्थिकस्तरः शुद्धात्मानुभवः मोक्षः। निर्विशेषत्वस्य लौकिकस्तरे अनुभवः काव्यव्यापारं विना अन्यव्यापारेण न भवति। अवच्छेदकावच्छिन्न व्यापारेण तु अवश्यं न भवति, होमादिभिः न भवति। पुनः सुऔजसमौषठाभ्यां भिस्गेभ्यां भिस् इत्युच्यते चेदपि न भवति। हे बहु दुःखं भवति, भवतु, अरे वस्तुस्थितिम् अङ्गीकरोतु। काव्यव्यापारेण एव तद् भवति। तस्मात् एषः कथयति, सः कदाचिदपि वाच्यतां न अधिशेते। अत्र वृत्तिभागे अस्ति न, किञ्चित् दृष्ट्वा गच्छामि। यदूचे भट्टनायकेन, भट्टनायकः गुप्तपादकाले अत्यन्तं प्रसिद्धः विद्वान् साहित्यशास्त्रे। यदूचे भट्टनायकेन अंशत्वं न रूपता। पूर्वमुक्तमासीत् ध्वनिर्नामापरो योऽपि व्यापारो व्यञ्जनात्मकः तस्य सिद्धेऽपि वेदे स्यात् काव्येंशत्वं न रूप। काव्ये ध्वनिः इति कश्चित् व्यापारः स्यात्, किन्तु तस्य अंशत्वमेव न रूपता। अंशत्वं नाम अप्रधानता, न रूपता, न प्रधानता अस्ति तदस्य। यदूचे भट्टनायकेन, ऊचे नाम ज्ञायते खलु, ऊचे उच्यते, ऊचे इति लिट्रूपम्। अंशत्वं न रूपता इति तद् वस्त्वलङ्कारध्वन्योरेव यदि नामोपालम्बः रसत्वनिस्तु तेन एव आत्मतया अङ्गीकृतः। अंशत्वं न रूपता इति यदुक्तं तत् वस्तुध्वन्यभिप्रायेण अलङ्कारध्वन्यभिप्रायेण अस्ति वा तर्हि भवतु इत्यर्थः। पूर्वमपि इत्थमेव उक्तम्। रसध्वनिस्तु तेन एव आत्मतया अङ्गीकृतः। रसचर्वणात्मनः तृतीयस्य अंशस्य अभिधा भावनांशद्वय उत्कीर्णत्वेन निर्णयात्। सत्यं रस एव पर्यन्ते तिष्ठति इति भट्टनायकः अपि अभिप्रैति। यतोहि तस्य मते अभिधा सर्वान् अर्थान् प्रतिपादयति, एकाकिनी एव। अभिधाया प्रतिपादितान् अर्थान् सहृदयः भावयति,
तत्र भावना इति व्यापारः तेन अङ्गीकृतः। अभिधा भावना भोगीकरणं। भावना यथा यतं सम्पद्यते तदा रसभोगः भवति। तत्र किमुक्तं लोचनकारेण रसचर्वणात्मनः तृतीयस्य अंशस्य रसास्वाद्यरूपी तृतीयः अंशः प्रथमम् अर्थोपस्थापनम् अभिधया, द्वितीयतः भावना, तृतीयतः भोगीकरणम् अथवा आस्वादः, चर्वणा नाम आस्वादः। एवम् अंशत्रयमङ्गीकरोति भट्टनायकः। भट्टनायकमते अत्र अन्ते लभ्यमानयः रसः अयमेव साररूपः काव्यस्य। पुनः अयम् अभिधया न प्रतिपाद्यते। अयम् भावनाबलात् आत्मनि आत्मना अनुभूयते। एतत् नाट्यशास्त्रव्याख्याने बहु सम्यक् विवृतमस्ति। अभिनवगुप्तस्य भट्टनायकस्य च मध्ये महत् पार्थक्यमेव नास्ति। महत् पार्थक्यं नास्ति। पुनः साधारणीकरण सिद्धान्तम् उक्तवान् भट्टनायकः, अभिनवगुप्तेन न उक्तम्। रससिद्धान्तस्य की पायिण्ट् तत्रैव अस्ति। तस्मात् भट्टनायकः अत्यन्तं चतुरः, स्वानुभवं सम्यक् लक्षयति इत्यत्र न संशयः। किन्तु सः अभिधा एकामेव वृत्तिं एककामेव वृत्तिम् अङ्गीकरोति। लक्षणापि नास्ति, व्यञ्जनापि नास्ति इति तस्य मतम्। तृतीयः चर्वणात्मनः तृतीयस्य अंशस्य अभिधा भावना अंशद्वय उत्तीर्णत्वेन निर्णयात्। अभिधा भावना इति अंशद्वयमस्ति, आभ्याम् उत्तीर्ण पृथग्भूतः अयम् इति निर्णयः तेनैव कृतः अस्ति। तस्मात् काव्ये अंशत्वं न रूपदाध्वनेः इति यदुक्तं तत् रसध्वन्यभिप्रायेण तत्सिद्धान्तानुसारेण अपि न सिद्ध्यति। वस्तुध्वन्यादिभिप्रायेण भवतु नाम इत्यर्थः। भावना भावना शब्दस्य भावना पुनः पुनरनुसन्धानात्मा इति लिखति। भावना पुनः पुनरनुसन्धानलक्षणा भावना। अत्रैव साधारणीकरणं। यः पश्यतु, अभिधया प्रथमम् अर्थं गृह्णाति, कः गृह्णाति? आत्मा एव गृह्णाति। भावयति कः? आत्मा। अयमेव अत्रापि। इदानीं भावनायां क्रियमाणायां पूर्णतया आत्मा निर्विशेषो भवति। निर्विशेषस्तरस्य चर्वणास्तरः उच्यते। अयमेव आत्मा। वस्त्वलङ्कारध्वन्योः रसध्वनिपर्यवसन्नत्वम् एव इति वयमेव वक्ष्यामः तत्र तत्र इति आस्तां तावत्। वस्तुध्वनिः अलङ्कारध्वनिश्च रसध्वनौ एव पर्यवस्यतः तयोः स्वप्रतिष्ठा नास्ति। ध्वनित्रयमस्माभिरङ्गीकृतमस्ति। वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिः। अत्र वस्तुध्वनिः, रसध्वनिः, वस्तुध्वनिः, अलङ्कारध्वनिश्च रसे एव पर्यवस्यते।
रसः न कुत्रापि पर्यवस्यते। तस्मात् वस्तुध्वनिः अलङ्कारध्वनिः एव काव्यस्यात्मा इत्यत्र अस्माकम् आग्रहः नास्ति। रसध्वनिः काव्यात्मा इति अस्मद्ग्रन्थः। पट्टनायकस्यापि निर्णयः तथैव, रस एव प्रधानः। अत्र अस्माभिः किं क्रियते? अभिधा वा लक्षणा वा व्यञ्जनाया वा इत्यर्थः स्वीक्रियते। सः वृत्तित्रय विभागं न करोति। अभिधा लक्षणा व्यञ्जना इति न करोति। अभिधा अयं वस्तुतः प्राभाकरः भवति पट्टनायकः, तस्मात् तथा अङ्गीकरोति। एका एव वृत्तिः ईशोरिव दीर्घदीर्घतरः इत्यस्ति खलु, तं सिद्धान्तम् अङ्गीकरोति पट्टनायकः। अस्माकमत्र परिच्छेदाः सन्ति, अन्यत् सर्वं समानम्। ध्वन्यालोके साहित्यशास्त्रस्य की पायिण्ट् सर्वम् एतत् की पायिण्ट् अस्ति, तत्सर्वं ध्वन्यालोके अस्ति। साहित्यशास्त्रस्य दार्शनिकदृष्टिः किञ्चित् भवतु ध्वन्यालोके। अपि च प्रथमोद्योतः अस्य ग्रन्थस्य प्रवेशकः भवति। प्रथमोद्योते एव सर्वसिद्धान्तः न लभ्यते, किञ्चिदस्ति, तथापि बहु सम्यक् अस्ति। अर्थात् अत्र समग्रसाहित्यशास्त्रपरिचयः न भवति। साहित्यशास्त्रपरिचयः यस्य अस्ति तस्य तत्र मार्मिकाः अर्थाः ज्ञायन्ते, तत्र दार्शनिकदृष्टिः उत्पद्यते।